नमः हरि श्री भरद्वाज मुनि कृतम् श्री नृसिंह द्वात्रिंशत् बीजमाला स्तोत्रम्। उद्गीताड्यं महाभीमम् त्रिनेत्रं चोग्र विग्रहं उज्ज्वलं तं श्रियाजुष्टं श्रीं श्रौं ह्रीं नृहरिं भजे। ग्रन्तान्तवेद्यं देवेशं गगनाश्रय विग्रहं गर्जनात्रस्त विश्वाण्डम् श्रीं श्रौं ह्रीं नृहरिं भजे। वीतिहोत्रे क्षणं वीरं विपक्षक्षयधीक्षितं विश्वंबरं विरूपाक्षं श्रीं श्रौं ह्रीं नृहरिं भजे। रंगनाथं दयानाथं दीनबन्धुं जगद्गुरुं रणकोलाहलं धीरं श्रीं श्रौं ह्रीं नृहरिं भजे। मन्त्रराजासनारूढं मार्ताण्डोज्ज्वलतेजसं मणिरत्नकिरीटाड्यं श्रीं श्रौं ह्रीं नृहरिं भजे। हा हा हुह्वादिगन्धर्वैः स्थूयमानपदाम्बुजम् उग्ररूपदरं देवं श्रीं श्रौं ह्रीं नृहरिं भजे। विधिवेदप्रदं वीरं विघ्ननाशं रमापतिं वज्रखड्गदरं धीरं श्रीं श्रौं ह्रीं नृहरिं भजे। विष्णुशब्ददलस्तम्भं दुष्टराक्षसनाशनं धुर्निरीक्षं दुरादर्शं श्रीं श्रौं ह्रीं नृहरिं भजे। ज्वलत्पावकसङ्काशं ज्वालामालामुखाम्बुजं धारिद्र्यनाशनं श्रीतं श्रीं श्रौं ह्रीं नृहरिं भजे। लम्बीजं देवतानाथं दीर्घवृत्तमहाभुजं लक्ष्म्यालिङ्गितवक्षस्कं श्रीं श्रौं ह्रीं नृहरिं भजे। तन्त्रीभुजजगत्कृत्स्नं धर्मवैकुण्ठनायकम् मन्त्रजापकसान्नित्यं श्रीं श्रौं ह्रीं नृहरिं भजे। सर्वाण्डकोशमालाड्यं सर्वाण्डान्तरवासिनम् अष्टास्यकण्ठभेरण्डं श्रीं श्रौं ह्रीं नृहरिं भजे। होमरान्कुशवज्राणां समदं श्रैर्मुखैस्थितं शत्रुक्षयकरं व्याघ्रं श्रीं श्रौं ह्रीं नृहरिं भजे। मुनिमानससञ्चारं भुक्तिमुक्तिफलप्रदं हयास्यं ज्ञानदातारं श्रीं श्रौं ह्रीं नृहरिं भजे। खं शब्दकङ्कणोपेतं कमलायतलोचनं सर्वैश्वर्यप्रदं क्रोडं श्रीं श्रौं ह्रीं नृहरिं भजे। नृलोकरक्षणपरं भूतोच्चाटनतत्परं
आञ्जनेय मुखं वीरं श्रीं क्षौं ह्रीं नृहरिं भजे सितवर्णं दीर्घनासं नागाभरणभूषितं खरुडास्यं महाधीरं श्रीं क्षौं ह्रीं नृहरिं भजे हं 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 शब्दसहितं मानवाराधनोत्सुकं फल्लोकवक्त्रं वीतिघ्नं श्रीं क्षौं ह्रीं नृहरिं भजे भीमाक्षनासिकोपेतं वेदग्रहणतत्परं धरणीद्रुतमुत्सङ्गं श्रीं क्षौं ह्रीं नृहरिं भजे षट्वक्त्रपूजितान् ग्र्यब्जं दृष्टकोद्रुतमण्डलं कोमलाङ्गं महासत्त्वं श्रीं क्षौं ह्रीं नृहरिं भजे नम्कारकिङ्किणीजालं ज्ञानमूर्तिं धरापतिं वराहाङ्गं मुदाराङ्गं श्रीं क्षौं ह्रीं नृहरिं भजे पयग्नं सर्वभूतानां प्रह्लादाभीष्टधायिनं नृसिंहस्तम्भसम्भोद्यं श्रीं क्षौं ह्रीं नृहरिं भजे द्रव्ययाच्नापरं विप्रं फलिमानमुषं हरिं वामनं रूपमास्ताय श्रीं क्षौं ह्रीं नृहरिं भजे मृत्युरूपं क्षत्रियाणां मुग्धस्निग्धमुखाम्बुजं जामदग्न्यं परं देवं श्रीं क्षौं ह्रीं नृहरिं भजे द्युम्शब्दयुक्तकोदण्डं दुष्टरावणमर्दनं रामं कमलपत्राक्षं श्रीं क्षौं ह्रीं नृहरिं भजे मृदङ्गगीतप्रणव श्रवणासक्तमानसं बलरामं हलधरं श्रीं क्षौं ह्रीं नृहरिं भजे द्युं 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 वेणुनादं ब्रह्मरुद्रादिसेवितं यशोदातनयं कृष्णं श्रीं क्षौं ह्रीं नृहरिं भजे नलिनाक्षं मग्निरूपं म्लेच्छनाशनतत्परं ज्वालामालापूरितांगं श्रीं क्षौं ह्रीं नृहरिं भजे मानायकं महासत्त्वं ममाभीष्टप्रधायकं मद्रक्षणपरं शान्तं श्रीं क्षौं ह्रीं नृहरिं भजे मृत्युटङ्कारसंयुक्तं शार्ङ्गदन्वानमीश्वरं सत्वस्त्राभरणोपेतं श्रीं क्षौं ह्रीं नृहरिं भजे यन्नामस्मरणात् सर्व भूतवेतालराक्षसाः शत्रवप्रलयं यान्ति श्रीं क्षौं ह्रीं नृहरिं भजे हं बीजं नादं सर्वेशं शरणं वरयां यहं उपायभूतं लक्ष्मीशं श्रीं क्षौं ह्रीं नृहरिं भजे फलश्रुति भरद्वाजकृतं स्तोत्रं मन्त्रजार्णवसंभवं सकृत्पठनमात्रेण
सर्वदुःख विनाशनम् राजवश्यम् जगद्वश्यम् सर्ववश्यम् बभेद्ध्रुवम् भूत प्रेत पिशाचादी व्याधि दुर्भिक्ष तस्कराः धूरा देव प्रणश्यन्ति सत्यम् सत्यम् न संशयः विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् सर्वार्थी सर्वमाप्नोति मोक्षार्थी मोक्षमाप्नुयात् यम् यम् कामयते चित्तम् तम् तम् प्राप्नोति निश्चयम् इति श्रीभरद्वाजमुनिकृतम्